இப்போ வந்து அதை ஓப்பன் பண்ணி வச்சு साम्राज्यपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्यां कवित्ववाराशिनिशाकराभ्यां दौर्भाग्यदावां बुधमालिकाभ्यां दूरीकृतानम्रविपत्ततेभ्यां नमो नमः श्री गुरुपादुकाभ्यां नताययो श्रीपतितां समीयो कदाचिदप्याशु दरिद्रवर्या मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नालीकनिकाशपदाहृदाभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टततीव्रताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कृपालिमौली व्रजरत्नकान्ति सरिद्विराजशकन्यकाभ्यां नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्रीगुरुपादुकाभ्यां पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाड्याब्धिसंशोषणवाडवाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां क्षमादिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां रमाधवाङ्घ्री स्थिरभक्तिदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वाचापराणाम् अखिलेष्टदाभ्यां स्वाहा सहायक्षधुरन्धराभ्यां स्वान्ताच भावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कामादिसर्पव्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां धृतमोक्षदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् अनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्यसाम्राज्यपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कवित्ववाराशिनिशाकराभ्यां दौर्भाग्यदावां बुधमालिकाभ्यां दूरीकृतानम्रविपत्ततेभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नताययो
anticipated aspects of Mahashivratri celebrations at Isha Yoga Center is the moment when Sadhguru consecrates millions of Rudraksh beads in the presence of Adi Yogi. These 5 million Rudraksh beads will be offered to Shiva devotees across India as part of the Rudraksha Diksha, and also to devotees around the world in select countries. Under Sadhguru's guidance since 2018, Isha has been offering Rudraksha Diksha to make Adi Yogi's grace available to all. Over 11 million Rudraksh have been offered to people from all walks of life, religion and creed. Rudraksh literally means the teardrops of Shiva. In Sadhguru's words, Rudraksha Diksha is an opportunity for people to soak in Shiva's tears of ecstasy. After the consecration process, these Rudraksha beads will reach towns and cities near you across India, where you can receive the Diksha. But do remember that given the volume of requests that we have already received, it may take some time for them to reach your city or town. You can also register to gift one Rudraksha Diksha to a family member or friend. We hope that you can make use of this offering for your well-being and that of your loved ones. पूजनाभ्यां नमो नमः श्री गुरु पादुकाभ्यां कवित्ववाराशि निशाकराभ्यां दौर्भाग्यदावां बुधमालिकाभ्यां दूरीकृतानम्र विपत्ततेभ्यां नमो नमः श्री गुरु पादुकाभ्यां तथाययो श्री पतितां समीयु कदाचिदप्याशो दरिद्रवर्या मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्री गुरुपादुकाभ्यां नालीकनिकाशपदारिणाभ्यां नानाविमोहादिनिवारिकाभ्यां प्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां कृपालिमौली व्रजरत्नकान्ति सरिद्विराज झषकन्यकाभ्यां नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्री गुरुपादुकाभ्यां खगेश्वराभ्यां जाड्याब्धिसंशोषणवाडवाभ्यां नमो नमः श्री गुरुपादुकाभ्यां शमाधिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिकाभ्यां प्रमादवाङ्घ्रि स्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां स्वाच्छापराणाम् अखिलेष्टदाभ्यां स्वाहा सहायाक्ष धुरन्धराभ्यां स्वान्ताच भावाप्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्यां कामादिसर्पव्रजगारुडाभ्यां प्रदाभ्यां बोधप्रदाभ्यां मृतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्यां अनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्यसाम्राज्यदपूजनाभ्यां नमो
सत्ततेभ्यां नमो नमः श्रीगुरुपादुकाभ्यां तथाययो श्रीपतितां समीयु कदाचिदप्याशु दरिद्रवर्या मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नालीकनिकाशपदारिणाभ्यां नानाविमोहादिनिवारिकाभ्यां नमः जनाभीष्टततिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कृपालिमौली व्रजरत्नकान्ते सरिद्विराजशतन्यकाभ्यां नृपद्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्रीगुरुपादुकाभ्यां पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीनखगेश्वरा